பூமாதேவி என்பர்கள் அனைவருக்கும் வணக்கம் இன்று இந்த வருடத்தின் இரண்டாயிரத்து இருபத்தி நான்காம் வருடத்தின் முதல் தேய்பிரை சஷ்டியாகும் தேய்பிரை என்றாலே அனைத்து பிரச்சனைகளும் ரோகங்களும் வியாதிகளும் தீர்ந்து போகும் என்பதாகும் திருச்சீரலைவாய் என்று அழைக்கப்படும் திருச்செந்தூர் செந்தில் ஆண்டவரை மனமுருக வேண்டி அங்கு வழங்கப்படும் பன்னீர் இலை வீபூதியை சாப்பிட்டதும் த பகவத் பகவத்பாதாலின் வயிற்று வழி அவதி நீங்கி குணமடைந்தார் இதனால் மகிழ்ச்சி அடைந்த ஆதிசங்கரர் செந்திலாண்டவரை துதித்து முப்பத்தி மூன்று ஸ்லோகங்களை இயற்றினார் இது ஸ்ரீ சுப்பிரமணிய புஜங்கம் என்பதாகும் புஜங்கம் என்றால் தோளால் நகர்ந்து செல்லும் பாம்பு என்று பொருள் இன்று இந்த சுப்பிரமணிய புஜங்கத்தினை பாராயணம் செய்து அனைவருக்கும் அனைத்து ரோகங்களும் நீங்க வேண்டும் என்று பிரார்த்திப்போம் सदा बालरूपापि विघ्नात्रिहन्त्री महातन्ति वक्त्रापि पञ्जास्य मान्या विधीन्त्रादिमृग्या गणेशा विधा मे विदत्तां श्रियं कापि कल्याणमूर्ति न जानामि शब्दं न जानामि सार्तं न जानामि पद्यं न जानामि गद्यम् चितेका शता हृदि द्योतते मे मुहासरन्ते किरश्चाभिचित्रं मयूरादिरूढं महावाक्यकूढं मनोहारिदेहं महच्चित्तकेहं महीदेवदेवं महावेदपावम् महादेवपालं भजे लोकपालं यदा सन्निधानं कदा मानवामे भवां बोधिवारं कदा ते ददैव इ दिव्यञ्जयन्सिन्धुधीरे य आ तमेदे पवित्रं पराशक्तिपुत्रं यदाप्ते तरङ्गालयं यादितुङ्गा तदैवापदसन्निधौ सेवदां मे इदी वोर्मिभङ् नृणां दर्शयन्तं सदा भावये हृत्सरोजे कुगन्धम् किरौमन्निवासे नरायेष्टिरूडा दता पर्वते राजते देष्टिरूडा इदीव रुब्रुवन् गन्धशैलातिरूडा स देवे मुते मे सदा षण्मुखोऽस्तु महाम्बोधिधीरे महापापचोरे मुनीन्त्रानुकूले सुगन्धाख्यशैले कुहायां वसन्दं स्वभासा लसन्दं जनार्दिं हरन्दं श्रयामोकुहन्दं लसत्वर्णके घेरुणां कामदोके सुमस्तोमसञ्जन्यमाणिक्यमञ्जे समुत्य सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशं रणत्तं सखे मञ्जुले चोणे मनोहारि लावण्यपीयूषपूर्णे मनषट्पतो मे भवक्लेदसप्त सदा मोदतां स्कन्दते पादपद्मे स्वर्णां पथिव्यां परैर्पासमाणां क्वनत्किङ्गिणि मे कलाशोभमानां लसत्तेमपट् द्योदमानां कडिम्बावयेस्कन्ददे दीप्यमानां पुलिन्दे सकन्याकनामोगतुङ्गतनालिङ्गनासक्तकाश्मीररागं नमस्यां यघं तारकारे दवोर स्वभक्तावने सर्वदा सानुरागम् वितक्लुप्ततण्डान् स्वलीलातृताण्डान् निरस्ते प्रशुण्डान् द्विषत्कालतण्डान् हरेन्द्राधिषण्डान् जगत्राणौण्डान् सता ते प्रसण्डान् श्रये पाहुतण्डान् सदा शारदा सम्मृगाङ्काय दिशुः समुत्यन्तये विदाच्चेत् समन्दात् सदा पूर्णबिम्बाकलङ्कैश्च हीना तथा त्वण्मुखानां ब्रुवेष्कन्धसाम्यं सहं सहंसानि सञ्जत् कटाक्षवलिपृङ्गसङ्गोज्ज्वलानि सुतास्यन्धि बिम्बातराणि च सूनो तवालोकये षण्मुखां पोरुहाणि <Sess> विशालेषु कर्णान्धदीर्घेष्वजस्रं दयास्यन्धेषु त्वादचवीक्षणेषु मयिष कडाक्षसकृत्पातितश्चेद्भवत्ते दयाशीलकानामकानि सुधागोद्भवो मेसि जीवेदि श्रद्धा जभन्मन्त्रमे सोमुता जगत जगन्नाद जगत्पारभृद्यो गिरिदो गिरिडोज्ज्वलेभ्यो नमो मस्तगेभ्य स्फुरद्रत्नकेयूरहराभिराम चलत्कुण्डलश्रीललसत्कण्डभाग कडौबीधवासाकरे चारुशक्ति पुरस्तात् तान्ममास्तान् पुरारेस्तज इहायाहित्सेधिहस्तान् प्रचार्या हवत्यादराच्छंकरे माधुरङ्गात् समुद्बत्य दादं श्रयन्दं कुमारं हराश्लिष्टकात्रं भजे बालमूर्तिम् कुमारे ससूणो गुहस्कन्धसेना पदे शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्दभक्ता तिहारिन् प्रबोधारकारे चदारक्ष मां त्वं प्रसान्दे त्रिये नष्टसंज्ञे विशिष्टे कपोत्कारि वक्त्रे भयोत्कम्बिकात्रे प्रयाणोन्मुखे मय्य नादे दतानि मे दयालो बवा कृुहत्वं कृदान्दस्य दूदेषु सण्डेषु को वा ो मयूरं समारुह्य मा बैरृदि त्वं पुरश्शक्तिपानिर्ममाया किचिक्रम् प्रणम्या सकृत्पादयो ते पदित्वा प्रसाद्य प्रभो प्रार्थयेणेकवारं न वग्धुं शमोहुं ददानीं दा कृपाप्ते न हार्यान्धकाले मनाहव्युपेक्षा सहस्राण्ड भोक्ता द्वयासूरनामा हदस्तार च दैत्य ममान्धर्हृदिस्थं मनक्लेशमेकं क्लेशमेकं नहंसे प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारा भवान् देन तव धन्यं न यासे भवद्भक्तिरोदं सदा क्लुप्तपादं ममादिं त्रिधुं नासयो मा सुधत्वम् अपस्मारकुष्टक्षयाच्च प्रमेहे ज्वरोन्मातकुल्मादिरोहान्मकान्द पिशास्य सर्वे भवत्पत्रभूतिं विलोक्य क्षणाद्धारकारे वन्दे त्रिषिस्कन्धमूर्ति श्रितौ स्कन्धकीर्ति मुखे मे पवित्रं सतातच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्धुलीना ममाशेषु भावा मुनीनामुदाहोरूणां भक्तिपाजा अभीष्टप्रदा सन्ति सर्वत्र देवा ऋणामन्द्यजानामभिस्वातदाने कुहाद्वैव मन्यं न जाने न जाने कलत्रं सुधापन्धुवर्गप्पसुर्वा नरो वादनारे गृहे ये मदीया यजन्तो न मन्दत्तु वन्दो भवन्दं स्मरन्तश्च ते सन्धु सर्वे कुमार मृका भक्षिणो तं सकाये स दुष्टा तथा व्यातयोपातकाये मदङ्गे भवच्छक्तिदीक्ष्णा कृपिन्ना सुदूरे विनच्यन्ति ते चोर्णितक्रौञशैलजनित्रीपिता स स्वपुत्रापराधं सहेतेन किं देवसेनातिनाद दे, अहं सादिपालो भवान् लोकदाद नम स्वापराधं समस्तं मगेश नमके हिने शक्तये साभिदुभ्यं नमच्चागदुभ्यं न पुनस्कन्दमूर्तेनमस्ते नमोतु जयानन्दभूमन् जया भारदामन् जया मोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो जय त्वं सदा मुक्तिदाने सुषोणो भुजङ्गाक्यवृत्तेन क्लुप्तं स्तवं यक् पठेद्भक्तियुक्तो गुहं सम्प्रणं य सपुत्रान् कलत्राण्डनं दीर्घमायु लभेत् स्कन्दसौयुज्मण्डेन रतः